ॐ श्री गणेशाय नमः। अथ श्री महामृत्युञ्जय कवचं विनियोगः। ॐ अस्य श्री महामृत्युञ्जय कवचस्य श्री भैरवऋषिः गायत्री छन्दः। श्री महामृत्युञ्जयो महारुद्रो देवता। ॐ बीजं जुं शक्तिः सह कीलकं हौमिति तत्त्वं चतुर्वर्ग साधने मृत्युञ्जय कवच पाठे विनियोगः। श्रीदेव्योवाच भगवन् सर्वधर्मज्ञ सृष्टिस्थिति लयात्मक मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय। श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत। तथैव सर्वदिग्पाला अमरात्वमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुप् मृत्युञ्जयः समुत्तिष्ठो देवता पार्वती पतिः देहारोग्यदलायुष्ट्वे विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनम् नाभिमुर्वारुकमिव पातु मां पार्वती पतिः वन्दनादुरुयुग्मं मे पातु वामाङ्गशासनः मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः जङ्घायुग्मं च मुक्षीय पातु मां चन्द्रशेखरः मामृताञ्च पदवयं पातु सर्वेश्वरो हरः प्रसौ मे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शम्भुः सर्वापद्विनिवारणः वारुण्यामर्धनारीशो वायव्यां पातु शङ्करः कपर्दे पातु कौबेर्या मेषान्यामीश्वरोऽवतु ईशानः सलिले पायद् घोरः पातु कानने अन्तरिक्षे वामदेवः पायात् तत्त्वपुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्वग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्यमायुरारोग्यदायकं त्रिसन्ध्यं यः पठेदेतन् मृत्युस्तस्य न विद्यते लिखितं भूर्जपत्रे तु य इदं मे व्यधारयेत् तं दृष्ट्वैव पालयन्ते भूतप्रेतपिशाचकः डाकिन्यश्चैव योगिन्यः सिद्धगन्धर्वराक्षसः बालग्रहादिदोषा हि नश्यन्ते तस्य दर्शनात् उपग्रहाश्चैव मारी भयं चोराभिचारिणः इदं कवचमायुष्यं कथितं तव सुन्दरे न दातव्यं प्रयत्नेन न प्रकाशयं कदाचन। हेमबाहुरुवाच आदिकन्द नमस्तुभ्यं नमस्ते व्यक्तयोनये कामचारणसिंहाय सर्वेप्सितप्रदाय च भक्तप्रिय नमस्तुभ्यं विष्णुचक्रप्रदाय च त्रिपुरघ्न नमस्तेस्तु नानासुरवरप्रद
नागार्जुनसहायस्त्वं काशीराजवरप्रद विद्यागोप्ता लोकसाक्ष्ये अन्धकदीपकेसरे नमो मोक्षप्रदात्रे च भगीरथवरप्रद नीलकण्ठ नमस्तुभ्यं मुमाप्रियकृते नमः। नमस्ते सच्चिदानन्द कुमार गुरुवे नमः। रामचन्द्र प्रतिष्ठात्रे पञ्चब्रह्म नमोऽस्तुते। क्षेत्रेश परमेशान ह्यपराध कुतो मया इदानीं करुणापङ्गः पूरयस्व मनोरथम्। श्रीगणेशाय नमः। अथ श्री महाकालस्तोत्रम्। दृष्ट्वा देवं महाकालं कालिकाङ्गं महाप्रभुं भार्गवः पतितो भूमौ दण्डवत्सुरपूजिते। भार्गव उवाच कलयन्तकालाग्निसमानभासं चतुर्भुजं कालिकयोपजुष्टं कपलखड्वाङ्गवराभयाढ्यकरं महाकालमनन्तमीडे। नमः परमरूपाय परामलस्वरूपिणे नियतिप्राप्तदेहाय तत्त्वरूपाय ते नमः। नमः परमरूपाय परमार्थैकरूपिणे वियन्माया स्वरूपाय भैरवाय नमोऽस्तुते। ॐ नमः परमेशाय परतत्त्वार्थदर्शिणे वियन्मायाध्यधीशाय दिविचित्राय सम्भवे। त्रिलोकेशाय गूढाय सूक्ष्माया व्यक्तरूपिणे पराकाष्ठादिरूपाय पराय सम्भवे नमः। ॐ नमः कालिकाङ्काय कालाञ्जननिभायते जगत्संहारकर्ते च महाकालाय ते नमः। नमः उग्राय देवाय भीमाय भयदायिने महाभयविनाशाय सृष्टिसंहारकारिणे। नमः परापरानन्द स्वरूपाय महात्मने परप्रकाशरूपाय प्रकाशानां प्रकाशिने। ॐ नमो ध्यानगम्याय योगिहृत्पद्मवासिने वेदतन्त्रार्थगम्याय वेदतन्त्रार्थदर्शिने। वेदागमपरामर्श परमानन्ददायिने तन्त्रवेदान्तवेद्याय सम्भवे विभवे नमः। धियां प्रचोदकं यत्तु परमं ज्योतिरुत्तमं तत्प्रेरकाय देवाय परं ज्योतिषे नमः। गुणाश्रयाय देवाय निर्गुणाय कपर्दिने अतिस्थूलाय देवाय यतिसूक्ष्माय ते नमः। त्रिगुणाय त्रिधीशाय शक्ते त्रितयशालिने नमस्त्रिज्योतिषे तुभ्यं त्रयक्षाय च त्रिमूर्तये। समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम्। एवं ध्यात्वा जपेन्नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं हालं पातु कलानिधिः। चक्षुषी चन्द्रमः पातु श्रुते पातु निशापतिः प्राणं छपाकरः पातु मुखं कुमुदबान्धवः। पातु कण्ठं च मे सोमः स्कन्धे जयवात्रिकस्तथा
करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः ऊरु तारापतिः पातु मृगाङ्को जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादौ विदुः सदा सर्वाण्यानि चाङ्गानि पातु चन्दुखिलं वपुः एतत्ते कवचं दिव्यं भुक्तिमुक्तिप्रदायकम् यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत्। श्रीदेव्योवाच भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय। श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदम् मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत तथैव सर्वदिग्पाला अमरात्वमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुप् मृत्युञ्जयः समुत्तिष्ठो देवता पार्वती पतेः देहारोग्यदलायुष्ट्वे विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनम् नाभिमुर्वारुकमिव पातु मां पार्वती पतेः वन्दनादुरुयुग्मं मे पातु वामाङ्गशासनः मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः जङ्घायुग्मं च मुक्षीय पातु मां चन्द्रशेखरः मामृताञ्च पदवयं पातु सर्वेश्वरो हरः प्रसौ मे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शम्भुः सर्वापद्विनिवारणः वारुण्यामर्धनारीशो वायव्यां पातु शङ्करः कपर्दे पातु कौबेर्या मेषान्यामीश्वरोऽवतु ईशानः सलिले पायद् घोरः पातु कानने अन्तरिक्षे वामदेवः पायात् तत्त्वपुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्वग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्यमायुरारोग्यदायकम् त्रिसन्ध्यं यः पठेदेतन् मृत्युस्तस्य न विद्यते लिखितं भूर्जपत्रे तु य इदं मे व्यधारयेत् तं दृष्ट्वैव पालयन्ते भूतप्रेतपिशाचकः डाकिन्यश्चैव योगिन्यः सिद्धगन्धर्वराक्षसः बालग्रहादिदोषा हि नश्यन्ते तस्य दर्शनात् उपग्रहाश्चैव मारी भयं चौराभिचारिणः इदं कवचमायुष्यं कथितं तव सुन्दरे न दातव्यं प्रयत्नेन न प्रकाशयं कदाचन हेमबाहुरुवाच आदिकन्द नमस्तुभ्यं नमस्ते व्यक्तयोनये कामचारणसिंहाय सर्वेप्सितप्रदाय च भक्तप्रिय नमस्तुभ्यं
विष्णुचक्रप्रदाय च त्रिपुरघ्न नमस्तेस्तु नानासुरवरप्रद नागार्जुनसहायस्त्वं काशीराजवरप्रद विद्यागोप्ता लोकसाक्ष्ये अन्धकदीपकेसरे नमो मोक्षप्रदात्रे च भगीरथवरप्रद नीलकण्ठ नमस्तुभ्यं मुमा प्रियकृते नमः नमस्ते सच्चिदानन्द कुमार गुरुवे नमः रामचन्द्र प्रतिष्ठात्रे पंचब्रह्म नमोऽस्तु ते क्षेत्रेश परमेशान ह्यपराध कुतो मया इदानीं करुणापङ्गः पूरयस्व मनोरथम् श्रीगणेशाय नमः। अथ श्री महाकालस्तोत्रम्। दृष्ट्वा देवं महाकालं कालिकांगं महाप्रभुं भार्गवः पतितो भूमौ दण्डवत्सुरपूजिते। भार्गव उवाच कलयन्तकालाग्निसमानभासं चतुर्भुजं कालिकयोपजुष्टं कपलखड्वाङ्गवराभयाढ्यकरं महाकालमनन्तमीडे। नमः परमरूपाय परामलस्वरूपिणे नियतिप्राप्तदेहाय तत्त्वरूपाय ते नमः। नमः परमरूपाय परमार्थैकरूपिणे वियन्मायास्वरूपाय भैरवाय नमोऽस्तु ते। ॐ नमः परमेशाय परतत्त्वार्थदर्शिणे वियन्मायाध्यधीशाय दिविचित्राय सम्भवे। त्रिलोकेशाय गूढाय सूक्ष्माय व्यक्तरूपिणे पराकाष्ठादिरूपाय पराय सम्भवे नमः। ॐ नमः कालिकाङ्काय कालाञ्जननिभायते जगत्संहारकर्ते च महाकालाय ते नमः। नम उग्राय देवाय भीमाय भयदायिने महाभयविनाशाय सृष्टिसंहारकारिणे। नमः परापरानन्द स्वरूपाय महात्मने परप्रकाशरूपाय प्रकाशानां प्रकाशिने। ॐ नमो ध्यानगम्याय योगिहृत्पद्मवासिने वेदतन्त्रार्थगम्याय वेदतन्त्रार्थदर्शिने। वेदागमपरामर्श परमानन्ददायिने तन्त्रवेदान्तवेद्याय सम्भवे विभवे नमः। धियां प्रचोदकं यत्तु परमं ज्योतिरुत्तमं तत्प्रेरकाय देवाय परं ज्योतिषे नमः। गुणाश्रयाय देवाय निर्गुणाय कपर्दिने अतिस्थूलाय देवाय यतिसूक्ष्माय ते नमः। त्रिगुणाय त्रिधीशाय शक्ति त्रितयशालिने नमस्त्रिज्योतिषे तुभ्यं त्रयक्षाय च त्रिमूर्तये। समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम्। एवं ध्यात्वा जपेन्नित्यं शशिनः कवचं शुभं शशिः पातु शिरोदेशं भालं पातु कलानिधिः। चक्षुषी चन्द्रमः पातु श्रुते पातु निशापतिः प्राणं क्षपाकरः पातु मुखं कुमुदबान्धवः।
पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः ऊरु तारापतिः पातु मृगाङ्को जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादौ विदुः सदा सर्वाण्यानि चाङ्गानि पातु चन्दुखिलं वपुः एतत्ते कवचं दिव्यं भुक्तिमुक्तिप्रदायकम् यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत्। श्रीदेव्योवाच भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय। श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत तथैव सर्वदिग्पाला अमरात्वमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुप्बुदाहृतन् मृत्युञ्जयः समुत्तिष्ठो देवता पार्वती पतिः देहारोग्यदलायुष्ट्वे विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनम् नाभिमुर्वारुकमिव पातु मां पार्वती पतिः वन्दनादुरुयुग्मं मे पातु वामाङ्गशासनः मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः जङ्घायुग्मं च मुक्षीय पातु मां चन्द्रशेखरः मामृताञ्च पदवयं पातु सर्वेश्वरो हरः प्रसौ मे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शम्भुः सर्वापद्विनिवारणः वारुण्यामर्धनारीशो वायव्यां पातु शङ्करः कपर्दे पातु कौबेर्या मेषान्यामीश्वरोऽवतु ईशानः सलिले पायद् घोरः पातु कानने अन्तरिक्षे वामदेवः पायात् तत्त्वपुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु इति ते कथितं दिव्यं कवचं सर्वकामदम् सर्वरक्षाकरं सर्वग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्यमायुरारोग्यदायकम् त्रिसन्ध्यं यः पठेदेतन् मृत्युस्तस्य न विद्यते लिखितं भूर्जपत्रे तु य इदं मे व्यधारयेत् तं दृष्ट्वैव पालयन्ते भूतप्रेतपिशाचकः डाकिन्यश्चैव योगिन्यः सिद्धगन्धर्वराक्षसः बालग्रहादिदोषा हि नश्यन्ते तस्य दर्शनात् उपग्रहाश्चैव मारी भयं चौराभिचारिणः इदं कवचमायुष्यं कथितं तव सुन्दरे न दातव्यं प्रयत्नेन न प्रकाशयं कदाचन हेमबाहुरुवाच आदिकन्द नमस्तुभ्यं नमस्ते व्यक्तयोनये कामचारणसिंहाय
सर्वेप्सितप्रदाय च भक्तप्रिय नमस्तुभ्यं विष्णुचक्रप्रदाय च त्रिपुरघ्न नमस्तेस्तु नानासुरवरप्रद नागार्जुनसहायस्त्वं काशीराजवरप्रद विद्यागोप्तालोकसाक्ष्ये अन्धकदीपकेसरे नमो मोक्षप्रदात्रे च भगीरथवरप्रद नीलकण्ठ नमस्तुभ्यं मुमाप्रियकृते नमः नमस्ते सच्चिदानन्द कुमार गुरुवे नमः रामचन्द्र प्रतिष्ठात्रे पञ्चब्रह्म नमोऽस्तु ते क्षेत्रेश परमेशान ह्यपराध कुतो मया इदानीं करुणापङ्गः पूरयस्व मनोरथम् श्रीगणेशाय नमः। अथ श्री महाकालस्तोत्रम् दृष्ट्वा देवं महाकालं कालिकांगं महाप्रभुं भार्गवः पतितो भूमौ दण्डवत्सुरपूजिते भार्गव उवाच कलयन्तकालाग्निसमानभासं चतुर्भुजं कालिकयोपजुष्टं कपलखड्वाङ्गवराभयाढ्यकरं महाकालमनन्तमीडे नमः परमरूपाय परामलस्वरूपिणे नियतिप्राप्तदेहाय तत्त्वरूपाय ते नमः नमः परमरूपाय परमार्थैकरूपिणे वियन्मायास्वरूपाय भैरवाय नमोऽस्तु ते। ॐ नमः परमेशाय परतत्त्वार्थदर्शिणे वियन्मायाध्यधीशाय धिविचित्राय सम्भवे त्रिलोकेशाय गूढाय सूक्ष्माया व्यक्तरूपिणे पराकाष्ठादिरूपाय पराय सम्भवे नमः ॐ नमः कालिकाङ्काय कालाञ्जननिभायते जगत्संहारकर्ते च महाकालाय ते नमः नमः उग्राय देवाय भीमाय भयदायिने महाभयविनाशाय सृष्टिसंहारकारिणे नमः परापरानन्द स्वरूपाय महात्मने परप्रकाशरूपाय प्रकाशानां प्रकाशिने ॐ नमो ध्यानगम्याय योगिहृत्पद्मवासिने वेदतन्त्रार्थगम्याय वेदतन्त्रार्थदर्शिने वेदागमपरामर्श परमानन्ददायिने तन्त्रवेदान्तवेद्याय सम्भवे विभवे नमः धियां प्रचोदकं यत्तु परमं ज्योतिरुत्तमं तत्प्रेरकाय देवाय परं ज्योतिषे नमः गुणाश्रयाय देवाय निर्गुणाय कपर्दिने अतिस्थूलाय देवाय यतिसूक्ष्माय ते नमः त्रिगुणाय त्रिधीशाय शक्ते त्रितयशालिने नमस्त्रिज्योतिषे तुभ्यं त्रयक्षाय च त्रिमूर्तये समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपेन्नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं हालं पातु कलानिधिः चक्षुषी चन्द्रमः पातु श्रुते पातु निशापतिः
प्राणं क्षपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः ऊरु तारापतिः पातु मृगाङ्को जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादौ विदुः सदा सर्वाण्यानि चाङ्गानि पातु चन्दुखिलं वपुः एतत्ते कवचं दिव्यं भुक्तिमुक्तिप्रदायकम् यः पठेत् शृणुयात् वापि सर्वत्र विजयी भवेत्। श्रीदेव्योवाच भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय। श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत तथैव सर्वदिग्पाला अमरात्वमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुप् मृत्युञ्जयः समुत्तिष्ठो देवता पार्वती पतेः देहारोग्यदलायुष्ट्वे विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनम् नाभिमुर्वारुकमिव पातु मां पार्वती पतिः वन्दनादुरुयुग्मं मे पातु वामाङ्गशासनः मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः जङ्घायुग्मं च मुक्षीय पातु मां चन्द्रशेखरः मामृताञ्च पदवयं पातु सर्वेश्वरो हरः प्रसौ मे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शम्भुः सर्वापद्विनिवारणः वारुण्यामर्धनारीशो वायव्यां पातु शङ्करः कपर्दे पातु कौबेर्या मेषान्यामीश्वरोऽवतु ईशानः सलिले पायद् घोरः पातु कानने अन्तरिक्षे वामदेवः पायात् तत्त्वपुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्वग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्य मायुरारोग्यदायकम् त्रिसन्ध्यं यः पठेदेतन् मृत्युस्तस्य न विद्यते लिखितं भूर्जपत्रे तु य इदं मे व्यधारयेत् तं दृष्ट्वैव पालयन्ते भूतप्रेतपिशाचकः डाकिन्यश्चैव योगिन्यः सिद्धगन्धर्वराक्षसः बालग्रहादिदोषा हि नश्यन्ते तस्य दर्शनात् उपग्रहाश्चैव मारी भयं चोराभिचारिणः इदं कवचमायुष्यं कथितं तव सुन्दरे न दातव्यं प्रयत्नेन न प्रकाशयं कदाचन हेमबाहुरुवाच
आदिकन्द नमस्तुभ्यं नमस्ते व्यक्तयोनये कामचारणसिंहाय सर्वेप्सितप्रदाय च भक्तप्रिय नमस्तुभ्यं विष्णुचक्रप्रदाय च त्रिपुरघ्न नमस्तेस्तु नानासुरवरप्रद नागार्जुनसहायस्त्वं काशीराजवरप्रद विद्यागोप्ता लोकसाक्ष्ये अन्धकदीपकेसरे नमो मोक्षप्रदात्रे च भगीरथवरप्रद नीलकण्ठ नमस्तुभ्यं मुमाप्रियकृते नमः नमस्ते सच्चिदानन्द कुमार गुरुवे नमः रामचन्द्र प्रतिष्ठात्रे पञ्चब्रह्म नमोऽस्तुते क्षेत्रेश परमेशान ह्यपराधः कुतो मया इदानीं करुणापङ्गः पूरयस्व मनोरथम् श्रीगणेशाय नमः। अथ श्री महाकालस्तोत्रम्। दृष्ट्वा देवं महाकालं कालिकाङ्गं महाप्रभुं भार्गवः पतितो भूमौ दण्डवत्सुरपूजिते। भार्गव उवाच कलयन्तकालाग्निसमानभासं चतुर्भुजं कालिकयोपजुष्टं कपलखड्वाङ्गवराभयाढ्यकरं महाकालमनन्तमीडे। नमः परमरूपाय परामलस्वरूपिणे नियतिप्राप्तदेहाय तत्त्वरूपाय ते नमः। नमः परमरूपाय परमार्थैकरूपिणे वियन्मायास्वरूपाय भैरवाय नमोऽस्तुते। ॐ नमः परमेशाय परतत्त्वार्थदर्शिणे वियन्मायाध्यधीशाय धिविचित्राय सम्भवे। त्रिलोकेशाय गूढाय सूक्ष्माया व्यक्तरूपिणे पराकाष्ठादिरूपाय पराय सम्भवे नमः। ॐ नमः कालिकाङ्काय कालाञ्जननिभायते जगत्संहारकर्ते च महाकालाय ते नमः। नम उग्राय देवाय भीमाय भयदायिने महाभयविनाशाय सृष्टिसंहारकारिणे। नमः परापरानन्द स्वरूपाय महात्मने परप्रकाशरूपाय प्रकाशानां प्रकाशिने। ॐ नमो ध्यानगम्याय योगिहृत्पद्मवासिने वेदतन्त्रार्थगम्याय वेदतन्त्रार्थदर्शिने। वेदागमपरामर्श परमानन्ददायिने तन्त्रवेदान्तवेद्याय सम्भवे विभवे नमः। धियां प्रचोदकं यत्तु परमं ज्योतिरुत्तमं तत्प्रेरकाय देवाय परं ज्योतिषे नमः। गुणाश्रयाय देवाय निर्गुणाय कपर्दिने अतिस्थूलाय देवाय यतिसूक्ष्माय ते नमः। त्रिगुणाय त्रिधीशाय शक्ते त्रितयशालिने नमस्त्रिज्योतिषे तुभ्यं त्रयक्षाय च त्रिमूर्तये। समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम्। एवं ध्यात्वा जपेन्नित्यं शशिनः कवचं शुभं शशिः पातु शिरोदेशं
हालं पातु कलानिधिः चक्षुषी चन्द्रमः पातु श्रुते पातु निशापतिः प्राणं छपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः ऊरू तारापतिः पातु मृगाङ्को जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादौ विदुः सदा सर्वाण्यानि चाङ्गानि पातु चन्दूखिलं वपुः एतत्ते कवचं दिव्यं भुक्तिमुक्तिप्रदायकम् यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत्। श्रीदेव्योवाच भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय। श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदम् मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत तथैव सर्वदिग्पाला अमरात्वमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुप् मृत्युञ्जयः समुत्तिष्ठो देवता पार्वती पतेः देहारोग्यदलायुष्ट्वे विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनम् नाभिमुर्वारुकमिव पातु मां पार्वती पतिः वन्दनादुरुयुग्मं मे पातु वामाङ्गशासनः मृत्योर्जानुयुगं पातु दक्षयज्ञविनाशनः जङ्घायुग्मं च मुक्षीय पातु मां चन्द्रशेखरः मामृताञ्च पदवयं पातु सर्वेश्वरो हरः प्रसौ मे श्रीशिवः पातु नीलकण्ठश्च पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शम्भुः सर्वापद्विनिवारणः वारुण्यामर्धनारीशो वायव्यां पातु शङ्करः कपर्दे पातु कौबेर्या मेषान्यामीश्वरोऽवतु ईशानः सलिले पायद् घोरः पातु कानने अन्तरिक्षे वामदेवः पायात् तत्त्वपुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु इति ते कथितं दिव्यं कवचं सर्वकामदम् सर्वरक्षाकरं सर्वग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्यमायुरारोग्यदायकम् त्रिसन्ध्यं यः पठेदेतन् मृत्युस्तस्य न विद्यते लिखितं भूर्जपत्रे तु य इदं मे व्यधारयेत् तं दृष्ट्वैव पालयन्ते भूतप्रेतपिशाचकः डाकिन्यश्चैव योगिन्यः सिद्धगन्धर्वराक्षसः बालग्रहादिदोषा हि नश्यन्ते तस्य दर्शनात् उपग्रहाश्चैव मारी भयं चोराभिचारिणः इदं कवचमायुष्यं कथितं तव सुन्दरे
न दातव्यं प्रयत्नेन न प्रकाशयं कदाचन। हेमबाहुरुवाच आदिकन्द नमस्तुभ्यं नमस्ते व्यक्तयोनये कामचारणसिंहाय सर्वेप्सितप्रदाय च भक्तप्रिय नमस्तुभ्यं विष्णुचक्रप्रदाय च त्रिपुरघ्न नमस्तेस्तु नानासुरवरप्रद नागार्जुनसहायस्त्वं काशीराजवरप्रद विद्यागोप्ता लोकसाक्ष्ये अन्धकदीपकेसरे नमो मोक्षप्रदात्रे च भगीरथवरप्रद नीलकण्ठ नमस्तुभ्यं मुमाप्रियकृते नमः। नमस्ते सच्चिदानन्द कुमार गुरुवे नमः। रामचन्द्र प्रतिष्ठात्रे पञ्चब्रह्म नमोऽस्तुते। क्षेत्रेश परमेशान ह्यपराध कुतो मया इदानीं करुणापङ्गः पूरयस्व मनोरथम्। श्रीगणेशाय नमः। अथ श्री महाकालस्तोत्रम्। दृष्ट्वा देवं महाकालं कालिकांगं महाप्रभुं भार्गवः पतितो भूमौ दण्डवत्सुरपूजिते। भार्गव उवाच कलयन्तकालाग्निसमानभासं चतुर्भुजं कालिकयोपजुष्टं कपलखड्वाङ्गवराभयाढ्यकरं महाकालमनन्तमीडे। नमः परमरूपाय परामलस्वरूपिणे नियतिप्राप्तदेहाय तत्त्वरूपाय ते नमः। नमः परमरूपाय परमार्थैकरूपिणे वियन्माया स्वरूपाय भैरवाय नमोऽस्तुते। ॐ नमः परमेशाय परतत्त्वार्थदर्शिणे वियन्मायाध्यधीशाय धिविचित्राय सम्भवे। त्रिलोकेशाय गूढाय सूक्ष्माय व्यक्तरूपिणे पराकाष्ठादिरूपाय पराय सम्भवे नमः। ॐ नमः कालिकाङ्काय कालाञ्जननिभायते जगत्संहारकर्ते च महाकालाय ते नमः। नम उग्राय देवाय भीमाय भयदायिने महाभयविनाशाय सृष्टिसंहारकारिणे। नमः परापरानन्द स्वरूपाय महात्मने परप्रकाशरूपाय प्रकाशानां प्रकाशिने। ॐ नमो ध्यानगम्याय योगिहृत्पद्मवासिने वेदतन्त्रार्थगम्याय वेदतन्त्रार्थदर्शिने। वेदागमपरामर्श परमानन्ददायिने तन्त्रवेदान्तवेद्याय सम्भवे विभवे नमः। धियां प्रचोदकं यत्तु परमं ज्योतिरुत्तमं तत्प्रेरकाय देवाय परं ज्योतिषे नमः। गुणाश्रयाय देवाय निर्गुणाय कपर्दिने अतिस्थूलाय देवाय यतिसूक्ष्माय ते नमः। त्रिगुणाय त्रिधीशाय शक्ति त्रितयशालिने नमस्त्रिज्योतिषे तुभ्यं त्रयक्षाय च त्रिमूर्तये। समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणं।
एवं ध्यात्वा जपेन्नित्यं शशिनः कवचं शुभं शशिः पातु शिरोदेशं हालं पातु कलानिधिः चक्षुषी चन्द्रमः पातु श्रुते पातु निशापतिः प्राणं छपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः ऊरु तारापतिः पातु मृगाङ्को जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादौ विदुः सदा सर्वाण्यानि चाङ्गानि पातु चन्दुखिलं वपुः एतद्धे कवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयात् वापि सर्वत्र विजयी भवेत्।